ओम आनो भद्रा देवानागो सख्यमुपसे भीमा भयं देवान आयो ततिरं जीवसेतान् पूर्वयं निवेदाहो महे भयं भयं मित्रमहिं दक्षमश्रिरम् अर्जमणं वरुणगुंसो मम सेना सरस्वतीनः सुभया महेश्वरात् पाण्डो बातो मयो भवस्मेशं तन्माता यथा वेद रक्षिता पायुरतः स्वस्ताय स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः मूर्खा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु मेघादस्वाः मरुतः कृष्णमानरः सुवन्द्याभानो विदधतिर्फुल्लः अग्निजुवामनः सूरचक्षुषो देवावसागमन्यः भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षरिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागसस्तनो दीर्घसेमहिभिः वहितं जलायो शतमिन्नो शरदो अन्तिदेवाजुप्रार्थसन्तानो नाम पुत्रासो पितरो भवन्ति मानो मध्यारीरिघटायुवन्तो आदित्यर्योरादित्यं तर्क्षमदिते माता सपिता सपुत्रा विश्वे देवा अदिते पञ्चजना अदितिर्जातमदितिर्जं त्वं द्योः शान्तिरं शान्तिरोखलयः शान्तिः वनस्पतयः शान्तिर्श्री देवा शान्तिर्म शान्तिः शान्तिरेव ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलायतनवरी तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतिं स्वामी लाभते संगयते संकितस्ते संपराजय तेषामिति परस्यामो हृदेशो भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलायतनवरी ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते रोगानशेषानपं शितुश्च अष्टादशकामान् सकलान् अभीष्टान् त्वमाश्रितानां विपन्नराणां त्वमाश्रिताय श्रेयतां प्रयन्ति शान्ति कर्मणि सर्वत्र शांति कर्मणि सर्वत्र तथा दुःस्वप्न दर्शने ग्रह पीड़ासु च ग्रासु मात्यं शृणुयान् मम ओम शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्थे हरे देवी नारायणी नमोस्तुते ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु अव्याधिना शरीरेण मनसा च निराधिना पूरयन्नरथिनमा शास्त्रं जीव शरणं शतम्